नमस्कार मित्राणि शुभसन्ध्या। पुनश्च अद्य वयमेव केचन संस्कृतभाषामनोविज्ञानं पुनश्च शिक्षणपद्धतीनां सम्पर्के आलोचनां कुर्मः। पूर्वमपि पञ्चेषु भागेषु वयं भिन्नभिन्नरूपेण प्रश्नानाम् आलोचनां कृतवन्तः। अद्य केचन नूतनप्रश्नान् अत्र पुनश्च आलोचयामः एव। प्रारम्भं कुर्मः। ततः पूर्वं ये खलु नूतनाः सन्ति ते तु अत्र संस्कृत मीडियम् इति इन्स्टाग्राम् मध्ये फलो कुर्वन्तु। इतः भवन्तः नियुक्तिसम्पर्कीयसूचनाः प्राप्स्यन्ति। टेलिग्राम् मध्ये प्रविशन्तु। इतः भवन्तः PDF आदिकं प्राप्स्यन्ति। आरम्भं कुर्मः। एतत् प्रश्नं पूर्वस्मिन् सत्रे आसीत्। अनुशासनहीनतायाः कारणं नास्ति, एतेषु कः विकल्पः भवति सम्यक् इति अत्र प्रश्नः आसीत्। अनुशासनहीनतायाः किं कारणं नास्ति। एकः बालकः अनुशासनहीनः भवति, तस्य कारणं किम् इति अत्र प्रश्नं करोति एव। अत्र पश्यामः चेत् शिक्षकाणां कार्यकुशलता भवेत्। तत्र नेतृत्वविषयम् उक्तवान् आसम्। शिक्षकाणां कार्यकुशलता इत्येव समुचीनं विकल्पं भवेत् एव। आरम्भं कुर्मः। प्रथमप्रश्नः अस्ति अद्यतन निबन्धात्मकपरीक्षा अपेक्षया का परीक्षा विश्वसनीया कथ्यते। परीक्षा तु वयं जानीमः एव। परीक्षा द्विविधा भवति। एकं भवति एव लिखितपरीक्षा, अन्य एका परीक्षा भवति मौखिकपरीक्षा। तर्हि निबन्धं भवति एव लिखितपरीक्षायाः अंशविशेषः। निबन्धपरीक्षायाः अपेक्षया का परीक्षा विश्वासयोग्या भवति इति प्रश्नं करोति एव। वस्तुनिष्ठपरीक्षा, भाषणपरीक्षा, साक्षात्कारपरीक्षा, लिखितपरीक्षा। यतोहि निबन्धपरीक्षा लिखितपरीक्षा अन्तर्भुक्ता अस्ति, अतः लिखितपरीक्षा न भवितुमर्हति। पुनश्च अत्र पश्यामः चेत् समुचितविकल्पः किं भवति अस्माकं वस्तुनिष्ठपरीक्षा। वस्तुनिष्ठपरीक्षामध्ये किं भवति, यदा छात्रः पठति वस्तुनिष्ठपरीक्षानिमित्तं तदा प्रत्येकं विषयस्य प्रत्येकम् अंशं सः स्पर्शं करोति। येन कारणेन सा परीक्षा विश्वासयोग्या भवति। निबन्धपरीक्षामध्ये किं भवति, तत्र कश्चन प्रश्नः किमपि अस्ति किन्तु तत्सम्बन्ध्य सम्यक् भाषाशैलीद्वारा उपस्थापनं करोति चेत् सः उत्तम अङ्कान् प्राप्तुम् अर्हति। यदि तत्र कः शिक्षकः पश्यति किन्तु सम्यक् रूपेण उत्तरपत्रस्य यदि मूल्याङ्कनं न करोति तत्रापि किं भवति, समस्या भवति एव। उत्तम अङ्कान् कदाचित् प्राप्स्यति न प्राप्स्यति, तत्र संशयः भवति। अतः समुचितविकल्पः वस्तुनिष्ठपरीक्षा इति भवति। अतः एव पात्रतापरीक्षा अथवा नियुक्तिसम्पर्कीयपरीक्षानिमित्तमेव अस्माकं सर्वदा एव वस्तुनिष्ठपरीक्षा प्रचलति एव। परवर्ती अस्ति प्रश्नः परीक्षाविषये सामान्यरूपेण अवगच्छन्तु। परीक्षा द्विविधा भवति। एकं भवति लिखित, अन्यम् एकम् अस्ति मौखिक। लिखितपरीक्षा समग्रभारते अथवा विश्वे लिखितनिबन्धपरीक्षारूपेण दृश्यते, अन्यथा वस्तुनिष्ठपरीक्षारूपेण दृश्यते। परवर्ती समये अस्ति शलाकपरीक्षा। मौखिकपरीक्षया अंशविशेषः भवति शलाकपरीक्षा अथवा साक्षात्कारः। साक्षात्कारः इत्युक्ते इण्टर्व्यू भवति। इण्टर्व्यू इति भवतः ज्ञानं भवेत् एव। शलाकपरीक्षा केवलं संस्कृतसाहित्यक्षेत्रे एव एषा परीक्षा दृश्यते, अन्यक्षेत्रे न दृश्यते एव। अग्रे गच्छामः। परवर्ती प्रश्नं भाषाशिक्षणस्य तृतीयं कौशलं भवति। वयं भाषां पाठयामः, संस्कृतभाषां पाठयामः अथवा या कामपि भाषां पाठयामः, तत्र तृतीयं कौशलं किं भवेत्। लेखः, भाषणं, श्रवणं, पठनं। पश्यामः चेत् अत्यन्तः सरलः प्रश्नः अस्ति। 2000 CST 22 मध्ये अपि आसीत् अयं प्रश्नः। भाषाशिक्षणस्य तृतीयं कौशलं किम् इति प्रश्नः अस्ति। पश्यामः चेत् तत्र समुचितविकल्पः भवति एव। भाषाशिक्षणस्य तृतीयं कौशलं भवति एव पठनम् इति। प्रथमं कौशलं भवति श्रवणं, द्वितीयं भवति भाषणं, तृतीयम् अस्ति पठनं, चतुर्थम् अस्ति एव लेखः अथवा लेखनम् इति। एकवारम् एतत् पश्यन्तु चित्रं। यदा कदापि वयं भाषां पाठयामः तस्मिन् समये अस्माकं यदि भाषाक्षेत्रे ऊर्ध्वगतिं प्राप्तुम् इच्छामः, इत्युक्ते उत्तमशक्तिम् उत्तमज्ञानं भाषाक्षेत्रे प्राप्तुम् इच्छामः, तदर्थं प्रारम्भिकसमये तस्यां भाषायाम् अस्माकं श्रवणज्ञानं भवेत्, द्वितीये भाषणज्ञानं भवेत्, तृतीये पठनम् आवश्यकं, चतुर्थे लेखनम् आवश्यकं। यथा मातृभाषा अस्ति, ओडियाभाषा अस्ति। पश्यन्तु ओडियाभाषाम् एकः बालकः प्रारम्भिकसमये शृणोति, गृहपरिवेशः शृणोति, अनन्तरं गृहतः भवतु अथवा समाजात् ओडियाभाषां शृणोति। परवर्ती समये भाषणेन वदति सः, अनन्तरं तत्सम्बन्धीयपुस्तकादिकं पठति, चतुर्थे सः लेखनस्य कार्यम् आरम्भं करोति। किन्तु अन्यभाषा यथा इङ्ग्राजीभाषा अस्ति अथवा संस्कृतभाषा, अत्र का समस्या अस्ति, अस्माकं विद्यालये प्रारम्भिकसमये लेखनकार्यस्य प्रारम्भं भवति, तत्र वर्णानां विषये, अनन्तरं पुस्तकस्य पठनकार्यं प्रारम्भः भवति, तदनन्तरं वयं तत्र प्रश्नानाम् उत्तरं वदामः, तद् भाषणे आगच्छति, चतुर्थे वयं संस्कृतं शृणुमः एव। अतः अधोगतिं कदा आगच्छति, यदि लेखनतः यदि वयं कार्यं प्रारम्भं कुर्मः एव। अतः सम्यक् विकल्पः अत्र पठनमासीत्। श्रवणं, भाषणं, पठनं, लेखनम् एवं प्रकारेण यदि गच्छति चेत् छात्रस्य भाषाज्ञानवर्धनं भवति। परवर्ती प्रश्नः अस्ति अध्यापकः नियमं कथयति तदनु उदाहरणानि प्रदर्श्य
उक्तनियमान् वदति। अत्र का पद्धतिः? प्रारम्भिकसमये अध्यापकस्य कार्यं नियमः वदति, सः नियमविषये वदति। व्याकरणशिक्षाक्षेत्रे एव अस्ति इति प्रश्नम् एव अवगच्छन्तु। प्रारम्भिकसमये शिक्षकः नियमान् वदति, नियमकथनात् परं सः उदाहरणं प्रति आगच्छति। एषा का पद्धतिः अस्ति इति प्रश्नं करोति। अन्वयपद्धतिः, अवरोहपद्धतिः, प्रत्यक्षपद्धतिः, आरोहपद्धतिः। पश्यन्तु, व्याकरणशिक्षादानक्षेत्रे अस्ति, अतः अन्वयपद्धतिः प्रत्यक्षपद्धतिः न भवितुमर्हति। यतोहि अन्वयपद्धतिः प्रत्यक्षपद्धतिः किं भवति? अन्वयपद्धतिः अस्ति पद्यशिक्षणे, प्रत्यक्षपद्धतिः अस्ति एव गद्यशिक्षणे। अतः अयं विकल्पद्वयं भवितुं न अर्हति। आरोहो अथवा अवरोहो भवितुम् अर्हति। आरोह अवरोह मध्ये पश्यन्तु, आरोहपद्धतिमध्ये किम् अस्ति? प्रारम्भिकसमये एव उदाहरणम् आगच्छति, अनन्तरमेव तत्र नियमनिर्धारणं भवति। किन्तु अवरोहपद्धतिमध्ये किं भवति? प्रारम्भिकसमये किम् आगच्छति? नाम नियमः आगच्छति। प्रारम्भिकसमये नियमस्य आगमनं भवति, अनन्तरमेव तत्र नाम अनन्तरमेव उदाहरणविषये शिक्षकः वदति। अत्र तथैव पश्यामः चेत् एकवारं अवरोहपद्धतिमध्ये किं भवति? प्रारम्भिकसमये नियमनिर्धारणं, द्वितीये भवति एव स्पष्टीकरणम्, अनन्तरं प्रयोगः अर्थात् उदाहरणं, पुनश्च पुनः परीक्षणम्। एवं प्रकारेण एतस्य क्रमः अस्ति। परवर्ती चतुर्थप्रश्नं पश्यन्तु। प्रश्नोत्तरमाध्यमेन श्लोकस्य अध्यापनं भवति चेत् का पद्धतिः? प्रश्नोत्तरद्वारा यदि वयं श्लोकं पाठयामः तर्हि सा का पद्धतिः इति उच्यते? दण्डान्वय, खण्डान्वय, प्रत्यक्ष, अनुवाद। पश्यामः चेत् तत्र समीचीनविकल्पं भवति एव। प्रत्यक्षपद्धतिद्वारा वयं गद्यं पाठयामः, अतः अयं विकल्पः नास्ति। अनुवादविद्धतिद्वारा अपि वयं गद्यं पाठयामः, अतः विकल्पः तृतीय चतुर्थ न भवितुमर्हति। अत्र कः भवितुं किं भवितुमर्हति? पश्यन्तु, खण्डान्वयपद्धतिः इति। दण्डान्वयपद्धतिमध्ये सम्पूर्णं श्लोकं तत्र गद्यरूपेण वक्तव्यं भवति, किन्तु खण्डान्वयमध्ये एकमेकं परिच्छेदं, यथा एकमेकम् अंशं नीत्वा वयं प्रश्नं कृत्वा प्रष्टुं शक्नुमः। अतः सम्यक् विकल्पः अत्र अस्ति, खण्डान्वयः इति। एतस्मिन् विषये सामान्यरूपेण अपि पश्यन्तु, अन्वयपद्धतिः द्विविधमस्ति। पद्यपाठने अन्वयपद्धतेः आवश्यकता अस्ति। अतः अन्वयपद्धतिः द्विविधम्, एकं दण्डान्वयः, अन्यमेकं खण्डान्वयः। दण्डान्वयपद्धतिमध्ये किं वदति? विद्यमानं प्रधानवाक्यं प्रारम्भिकसमये अन्वेषणीयं, यत् प्रधानमुख्यं वाक्यमस्ति तद् अन्वेषणीयं। प्रधानवाक्यस्य अन्वेषणात् अनन्तरं कर्ता, कर्म, क्रिया आदीनां ज्ञानम् आवश्यकं। तदनन्तरं क्रियाविशेषणानि अव्ययानि तत्र योजयित्वा लेखनीयानि। खण्डान्वयमध्ये किं भवति? प्रश्नोत्तरमाध्यमेन भवति। अत्र प्रारम्भिकसमये क्रियापदस्य अन्वेषणीयं, क्रियापदस्य अन्वेषणात् परं तत्र कर्तृपदं योजयतु, अनन्तरं पुनः एकमेकं पदं योजयित्वा अग्रे गच्छतु एव। सा पद्धतिः भवति खण्डान्वयपद्धतिः। यदि क्रियापदम् आधारीकृत्य प्रश्नं भवति, अनन्तरं पुनश्च कर्ता आधारितप्रश्नः आगच्छति, अनन्तरं कर्म आधारितप्रश्नः आगच्छति। एवं प्रकारेण खण्डान्वयपद्धतिः प्रचलति एव। कक्षायां मौनवाचनं करोति शिक्षकः छात्रः च छात्रः कोऽपि न। सम्यक् विकल्पः अत्र भवति। कक्षायां मौनवाचनम् इति पश्यामः चेत् तत्र मौनवाचनस्य कार्यं भवति छात्रस्य एव। वाचनविषये सामान्यरूपेण वदामि। वाचनं त्रिविधं भवति। एकम् अस्ति आदर्शवाचनम्। आदर्शवाचनं शिक्षकस्य कार्यं भवति, प्रथमे प्रचलति। द्वितीये आगच्छति एव अनुवाचनम्। अनुवाचनं भवति तत्र छात्रस्य एव कार्यं भवति। तत्र छात्रः यदा पठति तस्मिन् समये शिक्षकः तस्य सहायतां करोति। अतः प्रारम्भिकसमये शिक्षकस्य कार्यमस्ति आदर्शवाचनम्, अनुवाचने शिक्षकछात्र उभयोः कार्यं भवति। तृतीये अस्ति मौनवाचनं, यत् केवलं छात्रः करोति। परवर्ती प्रश्नं पश्यन्तु। संस्कृतभाषा अस्ति विश्लेषणात्मिका, संश्लेषणात्मिका, अन्वेषणात्मिका, उपयुक्तेषु किमपि न। पश्यामः चेत् समुचित उत्तरं भवति। अत्र संस्कृतभाषा एका अस्ति संश्लेषणात्मिका भाषा इति। प्रश्नः कदाचित् भवितुम् अर्हति, संस्कृतभाषा कीदृशी भाषा? संस्कृतभाषा संश्लेषणात्मिका भाषा, देवभाषा, आर्यभाषा, एवं प्रकारेण विविधाः तस्य पर्यायपदानि सन्ति एव। परवर्ती प्रश्नं पश्यन्तु। अधस्तनेषु किं संस्कृतशिक्षणस्य सामान्य उद्देश्यं भवेत्? भाषातत्त्वानां ज्ञानं, भाषणं लेखनं च, छात्राणां शब्दज्ञानस्य अभिवर्धनं, कल्पनाशक्तेः विकासः। अत्र समीचीनम् उत्तरं भवतः किं भवितुम् अर्हति? अत्र वक्तुं शक्नुवन्ति एव। अधस्तनेषु, अधः खलु ये विकल्पाः सन्ति, तेषु विकल्पेषु कः विकल्पः सम्यक् भवति? यत् संस्कृतभाषाशिक्षणस्य अस्माकम् एकम् उद्देश्यं न भवति। यदा कदापि भवन्तः प्रश्नं पश्यन्ति तस्मिन् समये एवं पश्यन्तु, यदि प्रश्नः कीदृशः अस्ति, पासिटिव् नेगेटिव् यदि प्रश्नः अस्ति, यदि एतत् प्रश्नं पश्यन्तु नेगेटिव् अस्ति एव, यदा नेगेटिव् प्रश्नः आगच्छति तस्मिन् समये प्रारम्भिककार्यं भवतः भवतु यद् अत्र पासिटिव् उत्तरं किमस्ति इति न भवति इति अस्ति। अतः निश्चितरूपेण पासिटिव् उत्तरम् अत्र भवेत् एव। पासिटिव् उत्तराणां पश्यन्तु, अनन्तरं नेगेटिव् उत्तरं पश्यन्तु, स्वयमेव भवन्तः उत्तरं प्राप्स्यन्ते।
परवर्ती प्रश्न अस्ति सम्पूर्णपाठस्य सारांशः पुनरावृत्ति शब्दार्थ विवेचनं च यस्मिन् सोपाने भवति तत् किं भवति? प्रस्तुतीकरणं, सामान्यीकरणं, प्रस्तावना, प्रयोग, अनुप्रयोगः। सम्पूर्णपाठस्य सारांशं वयं वदामः यत् अस्माकं हर्वटीयपञ्चपद्धतिः अस्ति किल, तस् सन्दर्भात् एव अस्ति। इदानीं हर्वटीयपञ्चपद्धतिः न प्रचलति, तस्मिन् स्थाने पद्धतित्रयं प्रचलति। अतः अत्र प्रश्नं करोति प्रस्तावना, सामान्यीकरणम्, अनन्तरम् आगच्छति मूल्याङ्कनम् इति। अत्र प्रश्नं करोति एव सम्पूर्णपाठस्य सारांशः पुनरावृत्ति शब्दार्थविवेचनं यस्मिन् सोपाने भवति तत् अथवा यस्मिन् सोपाने भवति तत् सोपानं किं भवति? अत्र पश्यामः चेत् सम्यक् उत्तरं भवति सामान्यीकरणम् इति। सामान्यीकरणमध्ये किं भवति? वयं तत्र सारांशं वदामः, पुनश्च पुनरावृत्तिप्रश्नान् पृच्छामः, शब्दानाम् अर्थमपि तत्र वदामः, अतः सम्यक् विकल्पः अत्र सामान्यीकरणम् इति अस्ति। प्रस्तावना तु जानीमः, प्रस्तावनामध्ये पूर्वज्ञानं प्रश्नं भवति एव। प्रस्तुतीकरणं कक्षया पूर्वं प्रचलति। प्रयोग अनुप्रयोगः अन्तिमकाले आगच्छति, मूल्याङ्कनम् इति वक्तुं शक्नुमः। अतः सम्यक् उत्तरम् अत्र भवति सामान्यीकरणम् इति। परवर्ती प्रश्नं पश्यन्तु। खण्डान्वयपद्धत्यां क्रियाणां ज्ञानाय अधस्तनेषु कः प्रश्नः समीचीनः? कुतः आगच्छति, कः करोति, किमर्थं गच्छति, किं करोति, एवं प्रकारेण चत्वारः विकल्पाः सन्ति एव। खण्डान्वयपद्धतिद्वारा क्रियाणां ज्ञानाय अधस्तनेषु कः प्रश्नः समीचीनः? अत्र पश्यन्तु, अत्र पश्यामः चेत् अत्र प्रश्नम् एकवारं सम्यक् रूपेण अवगच्छन्तु। क्रियायाः ज्ञानाय, क्रियाणां ज्ञानाय, क्रिया किं करोति तद् ज्ञातुम् अस्माकं प्रश्नः कीदृशः भवेत्? क्रिया किं करोति, क्रियापदस्य कार्यं किम् अस्ति तद् ज्ञातुं वयं कीदृशं प्रश्नं कर्तुं शक्नुमः इति प्रश्नमस्ति एव। अतः एतत् प्रारम्भिकसमये ज्ञातव्यमेव। कर्ता भवति चेत् कः करोति इत्युक्ते अत्र कर्तासम्बन्धीयप्रश्नः आगच्छति। किन्तु क्रिया किं करोति तद् ज्ञातुं कीदृशः प्रश्नम् अस्ति, नाम यथा किं करोति, अत्र सम्यक् विकल्पः, अत्र एतत् चतुर्थविकल्पः भवितुम् अर्हति। अग्रे वदामि कथं भवति इति। पश्यन्तु अत्र किं वदति, क्रियायाः कार्यं किम् अस्ति, पठति। अत्र प्रश्नः भवति किं करोति, अत्र प्रश्नः पठनं करोति। पठति इति क्रियापदम् अस्ति, यथा बालकः पठति। कर्तृपदं दृष्ट्वा आगच्छति, स्वयम् उत्तरम् आगच्छति, कः पठति, न रामः पठति। अनन्तरं पुनः प्रश्नम् आगच्छति, रामः किं करोति, रामः पठनं करोति। अनेन किं भवति, क्रियायाः ज्ञानं स्वयमेव आगच्छति एव। परवर्ती प्रश्नं प्रति गच्छामः। अत्र एकं वाक्यं भवेत्, येन वयं सम्यक् रूपेण उत्तरं वक्तुं शक्नुमः एव। वाक्यम् अभवत् एवं किञ्चित् संशयः भवति। परवर्ती प्रश्नः अस्ति, भारतीयशैक्षिक इतिहासे कदा महत् परिवर्तनं जातं? भारतीयशिक्षाव्यवस्थाक्षेत्रे कदा महत्त्वपूर्णपरिवर्तनं भवति? ऊनविंशशताब्द्यां, अष्टादशशताब्द्यां, सप्तदशशताब्द्यां, षोडशशताब्द्याम्। अत्र पश्यामः चेत् समीचीनम् उत्तरं भवति एव अष्टादशशताब्दी। अष्टादशशताब्दीमध्ये एव महत् परिवर्तनं भवति। 1858-57 तमे वर्षे एव भारते एव मेकाल् शिक्षायाः प्रारम्भः भवति। ततः पूर्वं भारते परम्परागतशिक्षणम् इत्यादिकम् आसीत्, किन्तु तस्मिन् समये एव किं भवति, अनुवादशिक्षणम् इत्युक्ते भण्डारकरपद्धत्या आरम्भः भवति। येन कारणेन अष्टादशशताब्द्यां भारतीयशिक्षाक्षेत्रे महत् परिवर्तनं भवति। ततः पूर्वम् अनुवाद सिस्टम् इति न आसीत्। पाश्चात्यशिक्षायाः प्रभावः अपि भारते न आसीत्, किन्तु नाम अष्टादशशताब्दीतः एव भारते शैक्षिकक्षेत्रे एकं महत्त्वपूर्णपरिवर्तनं भवति। परवर्ती प्रश्नः अस्ति, संस्कृतभाषामाध्यमेन अध्यापनं नाम? संस्कृतभाषामाध्यमेन पाठनं। संस्कृतं यदि संस्कृतमाध्यमेन पाठयति तर्हि सा का पद्धतिः इति पृच्छति एव। परम्परापद्धतिः, अन्वयपद्धतिः, व्याकरणानुवादपद्धतिः, प्रत्यक्षपद्धतिः। अत्र पश्यामः चेत् समीचीनम् उत्तरं भवति। यदि संस्कृतं भवन्तः संस्कृतमाध्यमेन पाठयन्ति तर्हि सा पद्धतिः भवति एव अस्माकं प्रत्यक्षपद्धतिः। प्रत्यक्षपद्धतिद्वारा वयं संस्कृतभाषामाध्यमेन पाठयामः। अन्यपद्धतिः परम्परागतपद्धतिमध्ये अपि अनुवाद रटनक्रिया अधिकम् आसीत्। अन्वयपद्धतिः तु पद्यशिक्षणम् अस्ति। व्याकरणानुवादपद्धतिः ट्रान्स्लेशन् मेथड् अस्ति, अत्र अनुवादं भवति। प्रत्यक्षपद्धतिमध्ये संस्कृतं संस्कृतेनैव पाठनीयं भवति स्म। परवर्ती प्रश्नः अस्ति, कस्यां पद्धत्यां प्रथमतः उदाहरणानि प्रस्तूय तदनन्तरं नियमनिर्धारणं भवति? का पद्धतिः अस्ति? अत्र प्रारम्भिकसमये उदाहरणम् आगच्छति, परवर्ती समये नियमं पृच्छति एव। प्रत्यक्ष, परोक्ष, आरोह, अवरोह। अत्र सम्यक् विकल्पः यदि भवन्तः जानन्ति वदन्तु एव। अत्र सम्यक् विकल्पः भवति आरोहपद्धतिः। आरोहपद्धतिमध्ये किं भवति, प्रारम्भिकसमये अत्र उदाहरणम् आगच्छति, परवर्ती समये स नियमं प्रति गच्छति। प्रत्यक्षपद्धतिः गद्यशिक्षादाने, परोक्षपद्धतिः अपि तथैव गद्यपद्यशिक्षादाने प्रचलति। अवरोहपद्धतिः व्याकरणशिक्षादाने भवति, किन्तु
अवरोह पद्धतिमध्ये किम् अस्ति, अत्र प्रारम्भिकसमये आगच्छति नियमनिर्धारणं, तदनन्तरं स्पष्टीकरणम्, अनन्तरम् उदाहरणम्, अन्ते प्रयोगः अथवा मूल्याङ्कनं। किन्तु अत्र किं भवति, आरोहपद्धतिमध्ये प्रारम्भिकसमये उदाहरणम् आगच्छति, अनन्तरं निरीक्षणं, पुनश्च नियमम् आगच्छति, अन्तिमे गत्वा एव परीक्षणं भवति। अतः सम्यक् विकल्पः अत्र भवति तृतीयविकल्पः इति। परवर्ती प्रश्नः अस्ति, प्राचीनकाले शिक्षायाः मुख्य उद्देश्यं किम् आसीत्? जीविका उपार्जनं, रसानुभूतेः सम्पादनं, पुरुषार्थचतुष्टयम् अथवा शुद्धम् उच्चारणम्। अत्र पश्यामः चेत् सम्यक् विकल्पः अत्र भवति, प्राचीनकाले शिक्षायाः मुख्यम् उद्देश्यम् आसीत् पुरुषार्थचतुष्टयप्राप्तिः इति। पुरुषार्थ इत्युक्ते धर्म अर्थ काम मोक्ष, एतदेव पुरुषार्थचतुष्टयम् आसीत्। एतत् सम्पादनमेव पूर्वकाले एव अस्माकं शिक्षायाः मूललक्ष्यमेव आसीत् एव। परवर्ती प्रश्नः अस्ति, ध्वनिरूपे स्थितानां भाषाणाम् अवतारणं किं भवति? ध्वनिरूपेण यद् अस्ति, यद् अहं वदामि तदेव यदि अहम् अत्र किं भाषारूपेण अवतरणं करोमि तर्हि तद् किम् उच्यते? पठनं, लेखनं, भाषणं, श्रवणं। समीचीनम् उत्तरं किं भवितुमर्हति, भवन्तः वक्तुं शक्नुवन्ति एव। ध्वनिरूपेण स्थितानां भाषाणाम् अवतारणं किं भवति? अत्र पश्यामः चेत् उत्तमं सम्यक् विकल्पः भवति एव, लेखनम् इति। ध्वनिरूपेण अहं पश्यन्तु, अहं वदामि रामः इति ध्वनिरूपेण वदामि, तद् भाषाद्वारा अवतारणं भवति। अतः किम्, अत्र रामः इति वदामि, अहं लिखामि, एतत् किम् अभवत्, लेखनकार्यम् अभवत् एव। अतः सम्यक् विकल्पः अत्र लेखनम् इति भवितुमर्हति। परवर्ती प्रश्नः अस्ति, संस्कृतभाषया प्राचीनतमं समुपलब्धा साहित्यं किं भवति? संस्कृतस्य प्राचीनतमसाहित्यं किम् अस्ति इति अत्र प्रश्नं करोति। यजुर्वेदः, अथर्ववेदः, ऋग्वेदः, सामवेदः। अत्र पश्यामः चेत् अत्र समुचितविकल्पं भवति, संस्कृतभाषायाः प्राचीनतमः समुपलब्धः साहित्यं भवति ऋग्वेदः इति। परवर्ती समये गद्यसाहित्यमिति पृच्छति चेत् तत्र यजुर्वेदः इति योजयतु। यजुर्वेदः प्रथमं गद्यसाहित्यं भवति। अतः एवं प्रकारेण गानात्मकं सामवेदः अस्ति, गायनयुक्तम् अस्ति। अतः गानयुक्तं प्रथमं साहित्यम् इति पृच्छते तत्र सामवेदः लिखतु। वेदानां वेदत्रयम् इत्युक्ते किम् इति अपि कदाचित् प्रश्नः भवितुमर्हति, तत्रापि तदपि ज्ञातव्यं। तद् ऋक् साम यजुर्वेदः भवति। अस्तु, संस्कृतसाहित्यस्य प्राचीनतमं समुपलब्धसाहित्यं किं भवति इत्युक्ते ऋग्वेदः अस्ति। एतत् सर्वेषां स्मरणे स्थापनीयम्। एते केचन नाम महत्त्वपूर्णप्रश्नाः अत्र वेदसम्पर्के भवति। वेदत्रयम् इत्युक्ते के भवन्ति, प्राचीनतमसाहित्यं किम् अस्ति इति प्रश्नं भवति। प्राचीनतमं गद्यसाहित्यम्, अतः प्रारम्भिकसमये गद्यसाहित्यस्य आरम्भः कुत्र दृश्यते इति अपि प्रश्नं कदाचित् आगच्छति। अतः एतत् सर्वं किञ्चित् मनसि स्थापनीयमेव। अग्रे परवर्ती प्रश्नं प्रति गच्छामः। संस्कृतभाषा सर्वासाम् आर्यभाषाणां का अस्ति? जनकः, जननी, भगिनी, जननी। सम्यक् विकल्पः किं भवितुमर्हति, भवन्तः वक्तुं शक्नुवन्ति एव। संस्कृतभाषा अन्य आर्यभाषाणां का अस्ति? अत्र सम्यक् विकल्पः भवति जननी इति। संस्कृतभाषा अन्य आर्यभाषाणां जननी अस्ति द्वितीयविकल्पः। भाषा तु भाषापरिवारसम्पर्के स्वतन्त्र वीडियो अस्ति, द्रष्टुमर्हन्ति। अस्माकं भाषा द्विविधं भवति, भारतीयभाषाणामपि एकम् आर्यभाषा अस्ति, अन्य एकम् अस्ति एव द्राविडभाषा इति। द्राविडभाषाणां भगिनीवत् अस्ति, किन्तु आर्यभाषाणां जननी अस्ति एव। परवर्ती प्रश्नः अस्ति, कस्मिन् भाषाविज्ञाने भाषायां प्रयुक्तानां सर्वेषां तत्त्वानां पारस्परिकविशिष्टे सन्दर्भे अध्ययनं क्रियते? कस्मिन् भाषाविज्ञाने भाषायां प्रयुक्तानां सर्वेषां तत्त्वानां किं भवति, पारस्परिकविशिष्टे सन्दर्भे अध्ययनं क्रियते? प्रायोगिकभाषाविज्ञाने, संरचनात्मकभाषाविज्ञाने, वर्णात्मकभाषाविज्ञाने, तुलनात्मकभाषाविज्ञाने। एतद् एकवारं विकल्पान् अवलोकयन्तु, स्वयम् उत्तरं प्राप्स्यन्ति एव। यथा पश्यन्तु, प्रायोगिक इत्युक्ते प्राक्टिकल् या भाषाविज्ञानम् अस्ति तत्र वा कदापि न भवति। रचनात्मक, यया भाषया वयं किं कुर्मः, रचनां कुर्मः, किं लिखामः, पठामः। वर्णात्मकभाषाविज्ञाने सर्वत्र वर्णाः सन्ति। तुलनात्मकभाषाविज्ञाने अत्र पश्यामः चेत् समुचितविकल्पः भवति एव। संरचनात्मकभाषाविज्ञाने एव सर्वेषां तत्त्वानां पारस्परिकविशिष्टसन्दर्भे अध्ययनमेव प्रचलति एव। परवर्ती प्रश्नः अस्ति, अधस्तनेषु किं मौखिकरूपं भवति? मौखिककार्यं किम् अस्ति इति प्रश्नं करोति एव। वाचिकक्रियायाः वर्णरूपं, यद् वयं मुखेन वदामः तदेव वर्णरूपेण लिखामः, एतत् मौखिकरूपं वा न? परवर्ती प्रश्नः अस्ति, वाक्रूपं भावप्रकटनस्य अभावः
वाणिरूपेण भावस्य प्रकटनस्य अभावः अस्ति एतद् मौखिकं रूपं वा वर्णात्मकशब्दैः वर्णात्मकशब्दैः भावनानाम् अभिव्यक्ति वर्णात्मकशब्दद्वारा भावनानाम् अभिव्यक्ति करणीयम् एतद् भवति वा अथवा स्पष्टलेखनम् एतेषु चतुर्षु विकल्पेषु कः विकल्पः सम्यक् अस्ति स्पष्टलेखनमपि न भवितुमर्हति यतोहि लिखति चेत् एतत् मौखिकरूपं लेखनमपि मौखिकम् एकं भवति एव क्षम्यताम् अत्र स्पष्टलेखनं नास्ति स्पष्टलेखनं तु लिखितरूपम् अस्ति पूर्णरूपेण लेखनम् अस्ति एव मौखिकरूपं किमस्ति यत् केवलं वदामः यत् यस्य नाम किं विषये किमपि उत्तरं न भवेत् एव कुत्रचित् लिपिबद्धं न भवेत् तत् सम्यक् विकल्पः भवति एव वर्णात्मकशब्दे भावानाम् अभिव्यक्तिः इति तृतीयविकल्पः एव सम्यक् अत्र भवितुमर्हति परवर्ती अस्ति लिखित अक्षराणां भाषितं रूपं किम् अस्ति भवति लिखित अक्षराणां वयं यद् लिखामः तस्य भाषितरूपं किम् अस्ति पठनं क्षणमेकं पठनं श्रवणं लेखः पाठनं लिखित अक्षराणां भाषितरूपं इत्युक्ते भाषणसम्पर्के एव पृच्छति एव श्रवणं पश्यन्तु पाठनम् अत्र केवलं किं भवति लिखित अक्षराणां भाषणरूपं किन्तु एतत् कस्यचित् द्वारा कृतकार्यं भवति लेखः तु न भवति यतोहि लेखः तु भाषणसम्पर्के न आगच्छति श्रवणमपि न भवति अतः सम्यक् विकल्पः अत्र भवति पठनम् इति लिखित अक्षराणां भाषितं रूपं किं भवति पठनमेव वयं यत् लिखितवन्तः तदेव पठामः चेत् भाषणं कुर्मः चेत् तद् भवति पठनम् इति पाठनं कस्यचित् द्वारा कृतं कार्यं यथा अहं पाठनं करोमि भवन्तः अनुपाठनं कुर्वन्ति शिक्षकः आदर्शपाठनं करोति छात्राः अनुपाठनं कुर्वन्ति एव अतः सम्यक् विकल्पः अत्र पठनम् इति भवति अन्तिमं प्रश्नं पश्यन्तु सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया एतस्य अर्थ अवगमनार्थं वयं लिखामः यत् सर्वे सुखिनः भवन्तु सर्वे निरामयाः सन्तु एतत् का पद्धतिः पुनश्च यत्र अस्माकं पद्धतिसम्पर्कीय प्रश्नः अस्ति दण्डान्वय प्रत्यक्ष खण्डान्वय परम्परागत पश्यामः चेत् अत्र समीचीनं विकल्पं भवति एव दण्डान्वय इति यतोहि प्रत्यक्षपद्धतिः पद्यशिक्षायां न प्रचलति खण्डान्वयपद्धतिः प्रचलति किन्तु खण्डान्वयपद्धतिः प्रश्नोत्तरात्मका अस्ति परम्परागतपद्धतिमध्ये केवलं श्लोकस्य मुखस्थीकरणमेव अस्ति तथा अयं विकल्पः न भवति एव अतः सम्यक् विकल्पः अत्र भवति दण्डान्वयपद्धतिः दण्डान्वयपद्धतिमध्ये सम्पूर्णं श्लोकम् एकस्यां पङ्क्त्यामेव लेखनीयम् अभवत् एव अतः मित्राणि एतदेव अद्यतनसत्रमासीत् यत्र वयम् एतावदेव भिन्नभिन्नप्रश्नानाम् अपि चर्चां कृतवन्तः पुनः मिलामः आगामिसत्रे तावत्पर्यन्तं विरमामि जयतु भारतं वन्दे संस्कृतं वन्दे मातरं धन्यवादः मित्राणि नमस्कारः।